अथ नवमोऽध्यायः। यथाकाशस्थितो नित्यं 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 वायुः सर्वत्र गोमहान् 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 यथाकाशस्थितो नित्यं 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 वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि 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 मत्स्थानीत्युपधारय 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 तथा सर्वाणि भूतानि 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 मत्स्थानीत्युपधारय
मत्स्थानीत्युपधारय तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय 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 प्रकृतिं यान्ति मामिकाम् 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 सर्वभूतानि कौन्तेय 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 प्रकृतिं यान्ति मामिकाम्
सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि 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 कल्पादौ विसृजाम्यहम् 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 कल्पक्षये पुनस्तानि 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 कल्पादौ विसृजाम्यहम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम्
कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य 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 विसृजामि पुनः पुनः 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 प्रकृतिं स्वामवष्टभ्य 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 विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्न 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 मवशं प्रकृतिर्वशात् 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 भूतग्राममिमं कृत्स्न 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 मवशं प्रकृतिर्वशात् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्न मवशं प्रकृतिर्वशात् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्न
मवशं प्रकृतिर्वशात् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्न मवशं प्रकृतिर्वशात् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्न मवशं प्रकृतिर्वशात् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्न मवशं प्रकृतिर्वशात् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्न मवशं प्रकृतिर्वशात् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्न मवशं प्रकृतिर्वशात् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्न मवशं प्रकृतिर्वशात् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्न मवशं प्रकृतिर्वशात् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्न मवशं प्रकृतिर्वशात् न च मान्तानि कर्माणि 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 निबध्नन्ति धनञ्जय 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 न च मान्तानि कर्माणि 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 निबध्नन्ति धनञ्जय उदासीनवदासीन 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 मसक्तन्तेषु कर्मसु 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 उदासीनवदासीन
मसक्तन्तेषु कर्मसु उदासीनवदासीन मसक्तन्तेषु कर्मसु उदासीनवदासीन मसक्तन्तेषु कर्मसु उदासीनवदासीन मसक्तन्तेषु कर्मसु उदासीनवदासीन मसक्तन्तेषु कर्मसु उदासीनवदासीन मसक्तन्तेषु कर्मसु उदासीनवदासीन मसक्तन्तेषु कर्मसु उदासीनवदासीन मसक्तन्तेषु कर्मसु उदासीनवदासीन मसक्तन्तेषु कर्मसु उदासीनवदासीन मसक्तन्तेषु कर्मसु न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीन मसक्तन्तेषु कर्मसु न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीन मसक्तन्तेषु कर्मसु न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीन मसक्तन्तेषु कर्मसु न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीन मसक्तन्तेषु कर्मसु न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीन मसक्तन्तेषु कर्मसु न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीन मसक्तन्तेषु कर्मसु न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीन मसक्तन्तेषु कर्मसु न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीन मसक्तन्तेषु कर्मसु न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीन मसक्तन्तेषु कर्मसु न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीन मसक्तन्तेषु कर्मसु मयाध्यक्षेण प्रकृतिः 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 सूयते सचराचरम् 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 मयाध्यक्षेण प्रकृतिः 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 सूयते सचराचरम् मयाध्यक्षेण प्रकृतिः
श्रूयते सचराचरम् मयाध्यक्षेण प्रकृतिः श्रूयते सचराचरम् मयाध्यक्षेण प्रकृतिः श्रूयते सचराचरम् मयाध्यक्षेण प्रकृतिः श्रूयते सचराचरम् मयाध्यक्षेण प्रकृतिः श्रूयते सचराचरम् हेतुनानेन कौन्तेय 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 जगद्विपरिवर्तते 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 हेतुनानेन कौन्तेय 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 जगद्विपरिवर्तते मयाध्यक्षेण प्रकृतिः श्रूयते सचराचरम् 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 हेतुनानेन कौन्तेय जगद्विपरिवर्तते मयाध्यक्षेण प्रकृतिः श्रूयते सचराचरम्
हेतुनानेन कौन्तेय जगद्विपरिवर्तते। यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नमवशं प्रकृतिर्वशात्। न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनमसक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्विपरिवर्तते। यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नमवशं प्रकृतिर्वशात्। न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनमसक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्विपरिवर्तते।